त्रिषष्टितमः सर्गः। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः। दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात्त्वं पादयोः पतितो मम। अभयन्ते भवेद्वीर सर्वमेवाभिधीयताम्। स तु विश्वासितस्तेन सुग्रीवेण महात्मना। उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत्। नैवर्क्षरजसा राजन्नत्वयानापि वालिना। वनन्निसृष्टपूर्वं हि भक्षितं तच्च वानरैः। एभिः प्रदर्शिताश्चैव वानरा वनरक्षिभिः। मधून्यचिन्तयित्वेमान् भक्षयन्ति पिबन्ति च। शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे। निवार्यमाणास्ते सर्वे भ्रुवो वैदर्शयन्ति हि। इमे हि संरब्धतरास्तथा तैः सम्प्रदर्शिताः। वारयन्तो वनात्तस्मात् क्रुद्धैर्वानरपुङ्गवैः। ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभ। संरक्तनयनैः क्रोधाद्धरयः प्रविचालिताः। पाणिभिर्निहताः केचित् केचिज्जानुभिराहताः। प्रकृष्टाश्च यथा कामं देवमार्गं च दर्शिताः। एवमेते हताः शूरास्त्वयि तिष्ठति भर्तरे। कृत्स्नं मधुवनं चैव प्रकामन्तैः प्रभक्ष्यते। एवं विज्ञाप्यमानन्तं सुग्रीवं वानरर्षभम्। अपृच्छत्तं महाप्राज्ञो लक्ष्मणः परवीरः। किमयं वानरो राजन् वनपः प्रत्युपस्थितः। कञ्चार्थमभिनिर्दिश्य दुःखितो वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना। लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः। आर्यलक्ष्मणसम्प्राह वीरो दधिमुखः कपिः। अङ्गदप्रमुखैर्वीरैर्भक्षितं मधुवानरैः। विचित्य दक्षिणामाशामागतैर्हरिपुङ्गवैः। नैषामकृतकृत्यानामीदृशस्यादुपक्रमः। आगतैश्च प्रमथितं यथा मधुवनं हितैः। धर्षितं च वनं कृत्स्नमुपयुक्तं च वानरैः। वनं यदाभिपन्नास्ते साधितं कर्म वानरैः। दृष्टा देवी न सन्देहो न चान्येन हनुमता। न ह्यन्यः साधने हेतुः कर्मणोऽस्य हनुमतः। कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे। व्यवसायश्च वीर्यञ्च श्रुतं चापि प्रतिष्ठितम्। जाम्बवान् यत्र नीता स्यादङ्गदश्च महाबलः। हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा। अङ्गदप्रमुखैर्वीरैर्हतं मधुवनं किल। वारयन्तश्च सहितास्तथा जानुभिराहताः। एतदर्थमयं प्राप्तो वक्तुं मधुरवागिह। नाम्ना दधिमुखो नाम हरिः प्रख्यातविक्रमः। दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः। अभिगम्य तथा सर्वे पिबन्ति मधुवानराः। न चाप्य दृष्ट्वा वैदेहीं विश्रुताः पुरुषर्षभ। वनं दत्तवरं दिव्यं
धर्षयेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुखां वाणीं सुग्रीववदनाच्युतां प्राहृष्यत भृशं रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवः प्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनन्तैः कृतकर्मभिः मर्षितं मर्षणीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनुमत्प्रधानान् शाखामृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीताधिगमे प्रयत्नम् प्रीतिस्फीताक्षौ संप्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अंगैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वो रासन्नां सोति मात्रन्ननन्द इत्यार्षे श्रीमद्रामायणे सुंदरकांडे त्रिषष्टितमः सर्गः चतुष्षष्टितमः सर्गः सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत् सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितशूरैर्दिवमेवोत्पपातः स यथैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद्भूमौ तद्वनं प्रविवेशः सप्रविष्टो मधुवनं ददर्श हरियूथपान् विमदानुत्थितान् सर्वान् मेहमानान् मधुदकं सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णमिदं हृष्टवदङ्गदम् सौम्य रोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद्रक्षिभिः क्रोधाद्भवन्तः प्रतिषेधिताः युवराजस्त्वमीशश्च वनस्यास्य महाबल मौर्ख्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हति आख्यातं हि मया गत्वा पितृव्यस्य तवानघ इहोपयातं सर्वेषामेतेषां वनचारिणां सत्वदागमनं श्रुत्वा सहैभिर्हरियूथपैः प्रहृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तानिति होवाच पार्थिवः श्रुत्वा दधिमुखस्यैतद्वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपाः तत्क्षमन्नेह न स्थातुं कृते कार्ये परन्तपाः पीत्वा मधु यथा कामं विश्रान्तावनचारिणः किंशेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः सर्वे यथा मां वक्ष्यन्ति समीत्य हरियूथपाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहम् नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं धर्षयितुं मया ब्रुवतश्चाङ्गदस्यैवं श्रुत्वा वचनमव्ययं
प्रहृष्टमनसो वाक्यमिदमूचुर्वनौकसः एवं वक्ष्यति को राजन् प्रभुः सन्वानरर्षभ ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तव चेदंसु सदृशं वाक्यन्नान्यस्य कस्यचित् सन्नतिर्हितवाख्याति भविष्यच्छुभयोग्यतां सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः स यत्र हरिवीराणां सुग्रीवः पतिरव्ययः त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यं पदात्पदं क्वचिद्गन्तुं हरिश्रेष्ठ ब्रूमः सत्यमिदं तु ते एवं तु वदतां तेषामङ्गदः प्रत्यभाषत बाढं गच्छाम इत्युक्त्वा उत्पपातमहीतलात् उत्पतन्तमनूत्पेतुः सर्वे ते हरियूथपाः कृत्वा काशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः तेऽम्बरं सहसोत्पत्य वेगवन्तः प्लवङ्गमाः विनदन्तो महानादं घना वातेरिता यथा अङ्गदेह्यननुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं समाश्वसि हि भद्रन्ते दृष्टा देवी न संशयः नागन्तुमिह शक्यन्तैरतीते समये हि नः न मत्सकाशमागच्छेत्कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यद्यप्यकृतकृत्यानामीदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत्पूर्वकैरभिरक्षितं न मे मधुवनं हन्यादहृष्टः प्लवगेश्वरः कौसल्यासु प्रजा राम समाश्वसि हि सुव्रत दृष्टा देवी न सन्देहो न चान्येन हनुमता न ह्यन्यः कर्मणो हेतुः साधनेऽस्य हनुमतः हनुमतिः सिद्धिश्च मतिश्च मतिसत्तम व्यवसायश्च वीर्यञ्च सूर्ये तेज इव ध्रुवं जाम्बवान्यत्र नेता स्यादङ्गदश्च बलेश्वरः हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रम ततः किल किला शब्दं शुश्रावासन्नमम्बरे हनुमत्कर्मदृप्तानां नर्दताङ्काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततश्रुत्वा निनादं तं कपीनां कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्धृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरं तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयत् दृष्टा देवीति हनुमद्वदनादमृतोपमम् आकर्ण्यवचनं रामो हर्षमापसलक्ष्मणः निश्चितार्थं ततस्तस्मिन् सुग्रीवः पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या चरममाणोऽथ राघवः परवीरः
बहुमानेन महता हनुमन्तमवैक्षत। इत्यार्षे श्रीमद्रामायणे सुंदरकांडे चतुष्षष्टितमः सर्गः।